देवी देवीमाहात्म्यं दुर्गासप्तशती द्वितीयोऽध्यायः महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः अस्य सप्तशतीमध्यमचरित्रस्य विष्णुऋषिः उष्णिक्छन्दः श्रीमहालक्ष्मीदेवता शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदः ध्यानम् श्री महालक्ष्मी प्रीत्यर्थे चरित्र पारायणे विनियोगः ध्यानम् ॐ अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुःकुण्डिकां दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवाळप्रभां सेवे सैरिभमर्दिनीमिह महलक्ष्मीं ऋषिरुवाच देवासुरमभूदिग्धं पूर्णमब्धशतं पुरा महिषेसुराणामधिपे देवानाञ्च पुरन्दरे तत्रासुरैर्महावीरीर्देवसैन्यम् पराजितम् जित्वा च सकलान् देवान् इन्द्रोभून्महिषासुरः ततः पराजिता देवाः पद्मयोनिम् प्रजापतिं पुरस्कृत्यगतास्तत्र गतास्तत्र यत्रेश गरुडध्वजौ यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरं सूर्येन्द्राज्ञनिलेन्दूनां यमस्य वरुणस्य च चा, अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणाभुवि विचरन्ति यथा मर्त्या महिषेन दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्ना स्मोवदस्तस्य विचिन्त्यताम् इत्थम् निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपूर्णस्य चक्रिनो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र, ज्वाला तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभूनारि व्याप्तलोकत्रयं द्विषा यदूक्षाभव तेजस्तेनाजात तमुखम यामेन चाभवन केशा बाहवो विष्णु तेजसा सौम्येन स्तनोरी मध्यम चैंद्रेन चाभव वारुणेन चंघोरुनितजसुव चा तेजसा पाद तदंगु्योंक वसूना चरांगु्यक च नासिका तस्यास्तु दन्ताः सम्भूता प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकद्रुक् चक्रं च दत्तवान् कृष्ण कृष्णसमुत्पाट्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेशुधि वज्रमिन्द्र समुत्पाट्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदंडा दंडम पाशं चाबूपतिर्दौ प्रजापतिश्चाक्षमालाम ददौ ब्रह्मा कमंडलुं समस्तरोमकूपेशु निजरश्मी दिवाक कालश्च दड तस्याश्चर्म च निर्मलम क्षीरोदाल हारम जरे च तथांबरे तथा दिव्यं कुंडले च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वदग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुळीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथाभेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरसि व्रसिचापराम् अददज्जलधिस्तस्यै पङ्कजं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं दनादिपः, शेषश्च सर्वनागेशो महामणि विभूषितम् नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्च साट्टहास मुहुर्मुहु तस्नादेन घोरण मापूरितं नभ अमायतातिमहता प्रतिश्दो महानभो चुक्षु सकलालोका चकंपिरे सचाल सकलाश्च महीधरा जयेति मुदा तामुचु सिंहवाहिनी तुष्टुर्मुनयच्चना भक्तिनम्रात्मूर्त दृष्ट्वा समस्त संक्षुद्धमैलोक्यमारय सन्नद्धाखिल सैनियास्ते सतुरुदा आह किमेत क्रोधादा भाष्य महिषासुरा अभ्यत तं शमशेषरसुर सदर्श देवीं व्याप्तलोकत्रयं व्यालोकत्रषा पादाक्रान्त्या न भुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्जानिस्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश चान्य इच्छतुरङ्ग बलान् विक्तः रथानामयैतैः षड्भिः महासुरः आयुध्यतैतानां च सहस्रेण महाहनुः पञ्चाशदभिः च सिलोमा महासुरः आयुतानां शतैः षड्भिः बाष्कलौ युयुधे रणे गजवाजी सहस्रौघैः रणे कैः परिवारितः वृत रोट्या युद्ध तस्ुद्यता बिड़ालाख्योयुता च पंचाश्वुत युयुधे संयुगे त्र रिवारता अने चुशोरथनागहय यु युयुधु संयुगे दिव्या सह त्र महासुरा कोटिकोटिसहस्त रिनाना तथा దేవీం ఖడ్గ ప్రహారైస్ తాం హంతుం ప్రచక్రము దేవీ తతస్థాని చండికా లీల యైవ ప్రచిచ్ఛేద శస్త్రాణ్యస్్రాణి చండికాీలయ ప్రచిఛేద నిజశ్రావర్షిణీ అనాయస్థానేవీ స్తూయమానార్షిభ ముమూర్చాసురదేహు శస్త్రాస్వ్వరీ సోపీ క్రుద్ధో ధృతసటో దహనకేసరీ सचारासुर सैन्यु वनेवताशन निश्वासान मुचेयाश्च युमारणेबिका तय सद्यसंभूता गण शत सहस्रश युदुस्ते परशुर्बिंदी नाशयंतो पट्टिश देवी दी शक्ुपिता अवादयता पटहां गणा शंखा परे मृदंग तथैवा तस्मिन् तस्म महोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टि खड्गादिभिश्च शतशो निजघान महासुरान पातयास चैवानिया घंटास्वन विमोिता असुरान भुविपाशेन बद्वाचान्याकर्षय कैचिधाता परे ವಿಪೋ ನಿನ ಗದಯ ಭುವಿ ಶೇರತೆ ವೇಮುಷ್ಚ ಕೇಚಿದೃಧಿ ಮುಸಲಿನ ಭೃಶಿನ್ ಪತಿ ಭೂಮೌ ಭಿನ್ನ ಶೂಲೇನ ವಕ್ಷಸಿ ನಿರಂತರ ಶರೌಘೇನ ಕೃತ ಕೇಚಿದ್ರ ನಜಿರೆ ಶ್ಯೇನಾಕಾರಿ ಪ್ರಾನ್ ಮುಚುಸ್ತ್ರೀದಶಾರ್ದನಾ ಕಾಂಚಿದಾಹವಶ್ಚಿನ್ನಶ್ಚಿನ್ನ ಗ್ರೀವಾಸ್ತಾಪ शिरांसी पेतुरन्येषा मने मध्ये विदारिता विच्छिन्न परे पेतुरुर्व्यं महासुरा एकक्षिचरण कैचिदेब्धता छिन्नेपि चाने शिरसि पतिता पुनरुत्थिता कबंधा युयुर्देव गृहीत परुध ननु तुश्चापरे त्रुग्दे तूर्यलयाश्रिता कबनदाश्चिन्न शिरसः खड्गशक्के दृष्टिपाणयः तिष्ठतिष्ठेति भाषणतो देवी मने महासुराः पातितै रत्नागाश्वैर्यसुरैश्च वसुंधरा अगम्या साभवत्त्र यत्राभूतसमहारणः शोणितौघा महानद्यस्य सद्यस्तत्र प्रसुस्त्रुः मध्ये चासुरसैन्यस्य वारणासुरवाजिना क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निने क्षयम् यथा वह्निस्तृणदारु महाचयं स च सिंहो महानादमुत्सृजन्दुत्केसरः शरीरेभ्यो मरारीनामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युग्धं महासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ जय श्री मकंडेयपुराणे सवर्णिन्वतरे देंी महात् महिषासुरसैन्यवधो नम द्वितय संपूर्ण आहुति ओम ओं ह्री साय सायुधाई सशक्तिका सपरिवार अष्टाविंशति अष्टाशति लक्ष्मी लक्ष्मीबीजाधीष्टाई महाहुतिं समर्पयामि नमः स्वाहा देवी महात्म्यै महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः सम्पूर्णम्